भवतां समेषां संस्कृत ईपीजी पाठशालायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। अधुना समासः इत्यमुं विषयम् अधिकृत्य अत्र पाठे बोधयितुम् अहं वाञ्छामि। अस्मिन् पाठे समासस्य परिचयः, समासस्य लक्षणानि, तेषां लक्षणानां युक्तायुक्तविचारः तथा समासोपयोगीनि सूत्राणि तथा अव्ययीभावसमासश्च इत्येते बिन्दवः अत्र पाठे चर्च्यन्ते। तत्र प्रथमः बिन्दुः भवति समासस्य परिचयः। तस्मिन् अंशे त्रयः विषयाः अत्र प्रस्तूयन्ते: समासशब्दार्थः, समासस्य निमित्तं, समासस्य प्रभेदाश्च। तत्र आदौ व्याकरणे पञ्चवृत्तयः प्रोक्ताः वर्तन्ते। ताश्च वृत्तयः कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनाद्यन्तधातुरूपवृत्तिश्च। का नाम वृत्तिः इति प्रश्नः अस्माकं मनसि उदेति। परार्ताभिधानं वृत्तिः इत्युच्यते। अभिधीयते अनेन इत्यभिधानम्। अत्र करणे ल्युट् प्रत्ययः सामान्ये नपुंसके वर्तते। परश्चासौ अर्थः परार्थः। परार्थस्याभिधानं परार्थ अभिधानं। विग्रहवाक्य अवयवपदार्थेभ्यः परः यः अन्यः वर्तते विशिष्टैकार्थरूपः तद् बोधकम् इति यावत्। एतासां पञ्चवृत्तीनां विग्रहवाक्यं भवति। वृत्त्यर्थावबोधकं वाक्यं विग्रहः इति कथ्यते। अर्थात् कृत् तद्धित समासैकशेष सनाद्यन्तवृत्तिभ्यः योग्यानां विभक्त्यन्तानां पृथक् प्रयुज्यमानानां पदानां समूहः इति। तच्च विग्रहवाक्यं द्विविधं, लौकिकम् अलौकिकञ्च। परिनिष्ठितत्वात् साधु लौकिकं भवति, यथा राज्ञः पुरुषः इति। प्रयोगानर्हत्वात् लोके प्रयोगानर्हत्वात् अलौकिकं यदस्ति तद् असाधु इत्युच्यते, यथा राजन्यस्पुरुषसु इति। तासु पञ्चसु वृत्तिषु अन्यतमः समासः षड्विधो भवति इति बुधाः। तद्यथा सुपां सुपा तिङा नाम्ना धातुनाथ तिङां तिङा सुबन्तेनेति विज्ञेयः समासः षड्विधो बुधैः इति। अत्र क्रमशः एतत् कारिकोक्त षड्विधसमासस्य उदाहरणानि अत्र कथयामि। सुपां सुपासः समासस्य उदाहरणं, सुबन्तस्य सुबन्तेन सह समासे उदाहरणं राजपुरुषः इति। सुपां तिङासः समासस्य तिङन्तेन सह समासस्य उदाहरणं पर्यभूषयत् इति। सुबन्तस्य प्रातिपदिकेन समासस्य उदाहरणं कुम्भकारः इति। सुबन्तस्य धातुना सह समासस्य उदाहरणं कटप्रूः इति। तिङन्तस्य तिङन्तेन समासस्य उदाहरणं पिबत खादत इति। तिङन्तस्य सुबन्तेन सह समासस्य उदाहरणं जहिस्तम्भः इति। तासु कृत् तद्धित समासैकशेष सनाद्यन्त धातुरूप पञ्चवृत्तिषु अन्यतमं समासमधिकृत्य अत्र मया प्रस्तूयते। को नाम समासः? समासशब्दस्य अर्थः कः? कदा समासो भवति? कति समासाः वर्तन्ते? तेषां लक्षणानि कानि? किम् इमानि लक्षणानि समासस्य यानि प्रोक्तानि वर्तन्ते तानि युक्तानि उत न इति एते विचाराः अत्र पाठे प्रस्तूयन्ते। आदौ समासशब्दस्य अर्थं पश्यामः। सम् इति उपसर्गपूर्वकात् अस् धातोः घञ् प्रत्यये कृते समासशब्दः निष्पद्यते। अयञ्च घञ् प्रत्ययः अकर्तरिचकारके संज्ञायाम् इति सूत्रेण कर्मार्थे भवति। अतएव सुबन्तं सुबन्तेन समस्यते इत्यर्थः लभ्यते। तथा च समस्यते इति समासः। समस्यते नाम एकीक्रियते। समासो नाम एकीकरणम् इत्यर्थः। पृथक् अवस्थितानां शब्दानाम् एकीकरणमेव समासः इत्युच्यते। तथा च समासः इति शब्दस्य पृथक् अवस्थितानां पदानाम् एकीकरणम् इत्यर्थः आयाति। यथा राज्ञः पुरुषः राजपुरुषः इति। राज्ञः पुरुषः इति पृथक् अवस्थितानि पदानि, तेषामत्र एकीकरणं भवति राजपुरुषः इति। कदा समासः भवति? समासस्य निमित्तं किम्? तर्हि तस्य समाधानम् उच्यते। समासः कदा भवति इति प्रश्ने येषां शब्दानां परस्परं विपेक्षा सामर्थ्यं न दृश्यते, परस्परम् अन्वयो न दृश्यते, ते शब्दाः न समस्यन्ते। तर्हि अधुना
किं नाम विपेक्षा सामर्थ्यम् इति मनसि आकांक्षा उदेति। सामर्थ्यं द्विविधं, विपेक्षा एकार्थी भावश्च इति। तत्र स्वार्थपर्यवसायिनां पदानाम् आकांक्षादिवशात् यः परस्परान्वयः तद्विपेक्षा सामर्थ्यम् इत्यभिधीयते। विशिष्टा अपेक्षा विपेक्षा इति व्युत्पत्त्या, सम्बद्धार्थः समर्थः इति व्युत्पत्त्या च विपेक्षा सामर्थ्यम् इति शब्दस्य अयमर्थः लब्धः। एकार्थी भावसामर्थ्यं नाम प्रत्येकम् अर्थवत्वेन गृहीतानां पदानां समुदायशक्त्या विशिष्टैकार्थप्रतिपादकत्वमेव। इदञ्च सामर्थ्यं वृत्तौ एव भवति। एवं विपेक्षा सामर्थ्ये सति पदानि एकीभवन्ति। यथा राज्ञः पुरुषः राजपुरुषः इति। अत्र राजशब्दार्थस्य पुरुषशब्दार्थेन सह अन्वयात् अनयोः पदयोः समासः भवति। येषां शब्दानां परस्परं विपेक्षा सामर्थ्यं न दृश्यते ते शब्दाः न समस्यन्ते। यथा पुरुषः राज्ञः अपत्यम् उपगोः इत्युच्यते। अत्र राजन् शब्दापत्यशब्दयोः परस्परम् अन्वयो नास्ति। अतः राजन् शब्दस्य अपत्यशब्देन न समासः। तत्र राजन् शब्दस्य पुरुषशब्दार्थेन सह अन्वयः, पुरुषशब्दार्थस्य राजन् शब्दार्थेन सह अन्वयः। एवं अपत्यशब्दार्थस्य उपगुशब्दार्थेन अन्वयः, उपगुशब्दार्थस्य अपत्यशब्दार्थेन अन्वयः। अतः राजन् शब्दार्थस्य अपत्यशब्दार्थस्य च परस्परम् अन्वयाभावात् राजन् अपत्यशब्दयोः समासः नास्ति। एवं च विपेक्षा सामर्थ्यं येषां शब्दानाम् अस्ति ते शब्दाः समस्यन्ते। अयमर्थः समर्थः पदविधिः इत्यस्मात् सूत्रात् लब्धः। क्वचित् विपेक्षा सामर्थ्ये असत्यपि सति प्रमाणे समासो भवति। यथा असूर्यं पश्याः राजदाराः अश्राद्धभोजी ब्राह्मणः इति। इत ऊर्ध्वं समासस्य प्रभेदान् अधिकृत्य कथयामि। समासः चतुर्धा इति प्रायो वादः। प्रायेण समासः चतुर्धा भवति इति। प्रायेण इति किमर्थम् उक्तं? तत्र पाणिनिना चत्वारः समासाः प्रोक्ताः। तत्पुरुषः, अव्ययीभावः, बहुव्रीहि, द्वन्द्वः इति। तत्र आदौ पाणिनिना अव्ययीभावसमासः उक्तः, ततः परं तत्पुरुषः, ततः परं बहुव्रीहि, ततः परं द्वन्द्वः इति। एवं च पाणिनिना उक्तत्वात् समासस्य एते एव भेदाः मुख्यतया वर्तन्ते। तथापि क्वचित् एतद् लक्षण अनाक्रान्तोपि कश्चन समासः वर्तते, सः केवलसमासः इत्यभिधीयते। अतः प्रायोवादः इत्युक्तं। कदाचित् पञ्च अपि भवितुमर्हति इति तात्पर्यम्। अथवा पूर्वोक्तकारिकायां सुबन्तस्य तिङन्तेनापि समासो दृश्यते इत्येवं रीत्या यत्र एतत् कथ्यमानानां समासानां लक्षणानाम् अनाक्रान्तत्वं यत्र वर्तते स च समासः सोऽपि समासत्वेन अङ्गीक्रियते। अतः तत्पुरुषसमासः अनेकधा वर्तते। तेषां निरूपणं तत्पुरुषसमासप्रकरणे क्रियते। तेषाम् अन्यतमः भवति कर्मधारयः। कर्मधारयस्य भेदः द्विगुः भवति। भूतपूर्वः, जीमूतस्येव इत्यादीनां समासानां तत्पुरुषादिसंज्ञानाक्रान्तत्वात् समासः चतुर्धा इति प्रायोवादः इत्युक्तं। पाणिनीयतन्त्रे अव्ययीभावः इति सूत्रेण अव्ययीभावसंज्ञा, तत्पुरुष इति सूत्रेण तत्पुरुषसंज्ञा, शेषो बहुव्रीहि इति सूत्रेण बहुव्रीहिसंज्ञा, चार्थे द्वन्द्वः इति सूत्रेण द्वन्द्वसंज्ञा च विधीयते। तत्पुरुषान्तर्गतकर्मधारयसंज्ञा तत्पुरुषसमानाधिकरणकर्मधारयः इति सूत्रेण भवति। तथा द्विगुसंज्ञा संख्यापूर्वो द्विगुः इति सूत्रेण भवति। तत्र द्विगोः च तत्पुरुषसंज्ञा द्विगुश्च इति सूत्रेण समुच्चीयते। यद्यपि तत्तत् समासविधायकानि सूत्राणि सन्ति बहूनि, तथापि पूर्वोक्तानि इमानि सूत्राणि प्रधानतया तत्तत् समाससंज्ञाविधायकानि सूत्राणि भवन्ति। इतः परं समासस्य लक्षणानि अत्र कथयामि। अत्र आदौ तत्पुरुषसमासस्य लक्षणं ब्रवीमि। तत्पुरुषसमासस्य लक्षणं तावत् उत्तरपदार्थप्रधानः तत्पुरुषः इति। उत्तरपदार्थप्राधान्यं नाम समासे यदुत्तरपदं तस्य यो अर्थः तस्य क्रियायाम् अथवा पदार्थान्तरेण वा अन्वयः भवति चेत् तदानीम् उत्तरपदार्थस्य प्राधान्यमस्ति इत्यर्थः। यथा राजपुरुषमानय इत्युच्यते, तर्हि अत्र पुरुषः आनीयते न तु राजा। पुरुषशब्दश्च उत्तरपदस्य अर्थः तस्यैव क्रियायाम् अन्वयदर्शनात् अत्र उत्तरपदार्थस्य प्राधान्यं वर्तते। अतः राजपुरुषः इत्यत्र यः समासः सः तत्पुरुषः इति कथ्यते। तथा च तत्पुरुषसमासस्य इदं लक्षणं पर्यवसितम् उत्तरपदार्थप्रधानः तत्पुरुषः इति। ततः परम् अव्ययीभावसमासस्य लक्षणम् उच्यते। अव्ययीभावसमासस्य लक्षणं भवति पूर्वपदार्थप्रधानः अव्ययीभावः इति। पूर्वपदार्थप्राधान्यं नाम पूर्वपदं यदस्ति तस्य यो अर्थः तस्य क्रियायाम् अथवा पदार्थान्तरे वा अन्वय एव। उपकृष्णं गच्छ इत्युच्यते।
उपकृष्णं गच्छ इत्यस्य कृष्णस्य समीपं गच्छ इत्यर्थः। अत्र सामीप्यम् उप इति शब्दस्य अर्थः भवति। अतः पूर्वपदस्य उप इति शब्दस्य यो अर्थः सामीप्यं तदर्थस्य अत्र प्राधान्यात् क्रियायाम् अन्वयात् पूर्वपदार्थप्राधान्यम् अत्र लब्धम्। अतः उपकृष्णम् इत्यत्र यः समासः सः अव्ययीभावः इति अवगन्तव्यः। अत्र एतदुत्तरं बहुव्रीहिसमासस्य लक्षणम् उच्यते। अन्यपदार्थप्रधानः बहुव्रीहिः इति। अन्यपदार्थप्राधान्यं नाम समस्यमानयोः पदयोः यौ अर्थौ ताभ्याम् अर्थाभ्यां भिन्नः यः अर्थः तस्य क्रियायाम् अथवा पदार्थान्तरे वा अन्वय एव उत्तरपदार्थप्राधान्यम् इति। पीताम्बरमाणय इत्यादौ समस्यमानयोः पीताम्बरपदयोः यौ अर्थौ ताभ्याम् अर्थाभ्यां भिन्नः यः अर्थः विष्णुः तस्य आनेन क्रियायाम् अन्वयदर्शनात् सः समासः बहुव्रीहिः इत्युच्यते। अथवा चित्रगुमाणय इत्युच्यते। चित्राः गावः यस्य सः चित्रगुः। चित्रगुमाणय इति कथिते न अत्र चित्राः गावः आनीयन्ते, अपितु चित्राणां गवां यः स्वामी देवदत्तो वा यज्ञदत्तो वा सः आनीयते। अतः अत्र समस्यमानयोः पदयोः यौ अर्थौ चित्राः गावः तेषां क्रियायाम् अन्वयो नास्ति। ताभ्याम् अर्थाभ्यां व्यतिरिक्तः यः अर्थः देवदत्तो वा यज्ञदत्तो वा तस्य क्रियायाम् अन्वयः दृश्यते। अतः अत्र बहुव्रीहिसमासः वर्तते इत्यवगन्तव्यः। स च बहुव्रीहिसमासः द्विविधः। तद्गुणसंविज्ञानबहुव्रीहिः अतद्गुणसंविज्ञानबहुव्रीहिः इति। तद्गुणसंविज्ञानबहुव्रीहिः नाम अन्यपदार्थस्य गुणानाम् अर्थात् विशेषणानां च क्रियायाम् अन्वय एव अथवा उत्तरपदार्थान्तरे अन्वय एव। क्वचित् तद्गुणसंविज्ञानबहुव्रीहौ समस्यमानयोः पदयोः यौ अर्थौ विशेषणीभूतौ तयोरपि क्रियायाम् अन्वयः दृश्यते। यथा लम्बकर्णमाणय इत्यत्र लम्बकर्णस्य गजस्यैव आनयनम् इति न, तत्र क्रियायां गजेन सह कर्णयोरपि क्रियायाम् अन्वयः दृश्यते। अतः अत्र तद्गुणसंविज्ञानबहुव्रीहिः इति अवगन्तव्यः। क्वचित् अतद्गुणसंविज्ञानबहुव्रीहौ समस्यमानयोः पदयोः यौ अर्थौ विशेषणीभूतौ तयोः क्रियायाम् अन्वयः न भवति। यथा लम्बकर्णं भोजय इत्युच्यते, तत्र भोजनक्रियायां कर्णयोरन्वयः न दृश्यते। एवं चित्रगुमाणय इत्यत्र चित्राणां गवाम् आनेन क्रियायाम् अन्वयो नास्ति, अपितु चित्राणां गवां स्वामी एव आनीयते। अतः अत्र अतद्गुणसंविज्ञानबहुव्रीहिः अवगन्तव्यः। एवं च समस्यमानयोः पदयोः यौ अर्थौ तयोः पदार्थयोरपि क्रियायाम् अथवा पदार्थान्तरे वा अन्वये दृष्टे सति तत्र तद्गुणसंविज्ञानबहुव्रीहिः अवगन्तव्यः। यत्र समस्यमानयोः पदयोः यौ अर्थौ विशेषणीभूतौ तयोः क्रियायाम् अन्वयाभावे अथवा पदार्थान्तरे अन्वयाभावे तत्र अतद्गुणसंविज्ञानबहुव्रीहिः इत्यवगन्तव्यः। तर्हि कुत्र तद्गुणसंविज्ञानबहुव्रीहिः अवगन्तव्यः, कुत्र अतद्गुणसंविज्ञानबहुव्रीहिः इति ज्ञातव्यः इति प्रश्ने अत्र यत्र समवायसम्बन्धेन वा संयोगसम्बन्धेन वा विशेषणं विशेष्ये वर्तते तत्रैव तद्गुणसंविज्ञानबहुव्रीहिः। लम्बकर्णमाणय इत्यत्र अवयवभूतयोः कर्णयोः समवायसम्बन्धेन अवयविनी वर्तमानत्वात् तत्र तद्गुणसंविज्ञानबहुव्रीहिः। पीताम्बरमाणय इति कथिते सवस्त्रः सः पुरुषः आनीयते, अतः अत्र पीतस्य अम्बरस्य वस्त्रस्य पुरुषेण सह संयोगसम्बन्धः वर्तते। अतः यत्र समवायसम्बन्धेन अथवा संयोगसम्बन्धेन विशेषणं विशेष्ये वर्तते तत्रैव तद्गुणसंविज्ञानबहुव्रीहिः। नायं नियमः सार्वत्रिकी। लम्बकर्णं भोजय इत्यादौ समवायसम्बन्धेन विशेषणस्य विशेष्ये सत्त्वेपि तत्र क्रियायाम् अन्वयः न दृश्यते। अतः लक्ष्यानुरोधादेव अयं विषयः अवगन्तव्यः। एवं च समवायसम्बन्धेन संयोगसम्बन्धेन विशेषणस्य विशेष्ये सत्त्वेपि क्वचित् अतद्गुणसंविज्ञानबहुव्रीहिः क्वचित् तद्गुणसंविज्ञानबहुव्रीहिः। ततः परं द्वन्द्वसमासस्य लक्षणम् अत्र ब्रवीमि। द्वन्द्वसमासस्य लक्षणं भवति उभयपदार्थप्रधानः द्वन्द्वः इति। उभयपदार्थप्राधान्यं नाम समस्यमानयोः पदयोः यौ अर्थौ तयोः उभयोरप्यर्थयोः क्रियायाम् अथवा पदार्थान्तरे अन्वय एव। रामलक्ष्मणौ आगच्छतः इत्यादौ रामलक्ष्मणयोः उभयोः आगमनक्रियायाम् अन्वयात् सः समासः द्वन्द्वः इत्यभिधीयते। एवं च समासानां लक्षणम् अत्र कथितं वर्तते। किम् इमानि समासानां लक्षणानि युक्तानि इति विचारः इत ऊर्ध्वं प्रस्तूयते। तत्पुरुषसमासलक्षणे कश्चन दोषः वर्तते। तत्पुरुषसमासस्य लक्षणमुक्तम् उत्तरपदार्थप्रधानः तत्पुरुषः इति। तस्य लक्षणस्य निष्कौशाम्बिः अतिकट्वः इत्यादि तत्पुरुषसमासे अव्याप्तिः। यतः निष्कौशाम्बिशब्देन कौशाम्ब्याः निर्गतस्य बोधनात् अतिकट्वशब्देन
कठ्वाम् अतिक्रान्तस्य बोधनात् उभयत्रापि अन्यपदार्थस्य प्राधान्यं दृश्यते न तु उत्तरपदार्थस्य। अतः अत्र उत्तरपदार्थप्राधान्यं नास्ति। अत्र उत्तरपदार्थस्य प्राधान्यं नास्ति इति कारणात् तत्पुरुषस्य यत् लक्षणमुक्तम् उत्तरपदार्थप्राधान्यमिति तदत्र अव्याप्तं वर्तते। अतः इदं लक्षणं युक्तं न भाति। ततः परं बहुव्रीहिसमासस्य लक्षणे दोषः वर्तते। अन्यपदार्थप्रधानः बहुव्रीहि इति बहुव्रीहिसमासस्य लक्षणम् उक्तं। द्वित्राः पञ्चशाः इत्यादि बहुव्रीहिस्थले अस्य लक्षणस्य अव्याप्तिः वर्तते। यतः द्वौ वा त्रयो वा इति द्वित्राः इत्यनेन बोधनात् तथा पञ्च वा षड् वा पञ्चशाः इत्यनेन बोधनाच्च उभयत्रापि उभयपदार्थस्य प्राधान्यं दृश्यते। एवं निष्कौशाम्बिः अतिकट्वः इत्यादौ निष्कौशाम्बिशब्देन कौशाम्ब्याः निर्गतस्य बोधनात् अतिकट्वशब्देन कट्वाम् अतिक्रान्तस्य बोधनात् अन्यपदार्थस्य तत्र प्राधान्यदर्शनात् तत्र तत्पुरुषसमासलक्षणस्य अतिव्याप्तिश्च दृश्यते। तद्वित्राः पञ्चशाः इत्यादौ बहुव्रीहिसमासलक्षणस्य अव्याप्तिः, निष्कौशाम्बिः अतिकट्वः इत्यादौ बहुव्रीहिसमासलक्षणस्य अतिव्याप्तिश्च वर्तते। अतः इदं बहुव्रीहेः यद्लक्षणमुक्तम् अन्यपदार्थप्रधानः बहुव्रीहिः इति तद् न युक्तं। ततः परम् अव्ययीभावसमासस्य यद्लक्षणमुक्तं पूर्वपदार्थप्रधानः अव्ययीभावः इति तस्य अव्ययीभावलक्षणस्य अव्याप्तिः दृश्यते। सप्तानां गङ्गानां समाहारः सप्तगङ्गम्, उन्मत्ता गङ्गा यस्मिन् तदुन्मत्तगङ्गम् इत्यादौ अन्यपदार्थस्य प्राधान्यं वर्तते। परन्तु इदम् उदाहरणम् अव्ययीभावसंज्ञकम् इत्यभिमतं वर्तते नदीभिश्च इति सूत्रेण अत्र समासात्। अतः अत्र अन्यपदार्थप्राधान्यात् बहुव्रीहेः लक्षणस्य अत्र अतिव्याप्तिः, अव्ययीभावसमासलक्षणस्य अत्र अव्याप्तिश्च वर्तते। अत्र अव्ययीभावसमासस्य लक्षणं न संगच्छते। पूर्वपदार्थप्राधान्यम् अत्र नास्ति, अन्यपदार्थः अत्र प्रधानः। तथा च अतिकट्वः इत्यादि तत्पुरुषसमासे अतिव्याप्तं वर्तते। तत्र अति इत्यस्य अर्थः भवति अतिक्रान्तः इति। अतिकट्वः इत्यस्य कट्वाम् अतिक्रान्तः इत्यर्थः। तर्हि तत्र पूर्वपदार्थप्राधान्यं दृश्यते इति तत्र तस्य लक्षणस्य पूर्वपदार्थप्रधानः अव्ययीभावः इति अव्ययीभावलक्षणस्य अतिकट्वः निष्कौशाम्बिः इत्यादौ अतिव्याप्तिश्च वर्तते। एवं च अव्ययीभावसमासस्य लक्षणं वर्तते पूर्वपदार्थप्रधानः अव्ययीभावः इति तस्य सप्तगङ्गम् उन्मत्तगङ्गम् इत्यादौ अव्याप्तिः तथा अतिकट्वः निष्कौशाम्बिः इत्यादौ अतिव्याप्तिश्च वर्तते। अतः अव्ययीभावसमासस्य यद्लक्षणं तद् न युक्तम् इत्यायाति। ततः परं द्वन्द्वसमासस्य लक्षणेपि कश्चन दोषः वर्तते। उभयपदार्थप्रधानः द्वन्द्वः इति कथ्यते। पाणिपादम् इत्युदाहरणं। पाणी च पादौ च अनयोः समाहारः पाणिपादम्। अत्र समाहारद्वन्द्वस्थले द्वन्द्वलक्षणस्य अव्याप्तिः। उभयपदार्थप्रधानः द्वन्द्वः इत्युक्तम्। अत्र समाहारस्य अन्यपदार्थस्य प्राधान्यं वर्तते। अतः अत्र द्वन्द्वसमासलक्षणस्य अव्याप्तिः। तथा द्वित्राः पञ्चशाः इत्यादिषु स्थलेषु उभयपदार्थप्राधान्यदर्शनात् तत्र च अतिव्याप्तिः वर्तते। अतः द्वन्द्वसमासस्य यद्लक्षणमुक्तम् उभयपदार्थप्रधानः द्वन्द्वः इति तद्लक्षणं न संगच्छते। तर्हि इमानि लक्षणानि दुष्टानि किमर्थं प्रोक्तानि इति प्रश्नः मनसि आयाति। तर्हि रेखागवयन्यायवत् इमानि लक्षणानि आश्रयितव्यानि। अतः तत्पुरुषसमासस्य किं लक्षणम् अथवा अव्ययीभावसमासस्य किं लक्षणम् इति प्रश्ने सति तत्पुरुषः इत्यस्मिन् अधिकारे यानि सूत्राणि वर्तन्ते, यानि लक्ष्याणि सिद्धानि तानि तत्पुरुषसंज्ञकानि भवन्ति। अव्ययीभावः इत्यधिकारे यानि सूत्राणि तैः सूत्रैः सिद्धानि लक्ष्यानि अव्ययीभावसंज्ञकानि। शेषो बहुव्रीहि इत्यस्मिन् अधिकारे यानि सूत्राणि वर्तन्ते तैः सूत्रैः सिद्धानि लक्ष्यानि बहुव्रीहिसंज्ञकानि। चार्ते द्वन्द्वः इत्यधिकारे यानि सूत्राणि वर्तन्ते अथवा चार्ते द्वन्द्वः इति सूत्रेण यानि लक्ष्यानि सिद्धानि तेषां लक्ष्याणां च द्वन्द्वः इति संज्ञा इति लक्षणं कर्तव्यम्। अतः रेखागवयन्यायवदेव इमानि पूर्वोक्तानि लक्षणानि आश्रयितव्यानि इति। एतावता समासस्य परिचयः, समासस्य निमित्तं, समासस्य प्रभेदाः, समासस्य लक्षणानि तथा समासस्य उक्तानां लक्षणानां युक्तायुक्तविचारश्च कृतः। इतः ऊर्ध्वं विशेषतः केन सूत्रेण समासः भवति, केन सूत्रेण समासविशेषसंज्ञाः भवन्ति, समासस्य सिद्धौ अत्यन्तम् उपयुक्तानि सूत्राणि कानि इत्येते विचाराः अत्र अग्रे प्रस्तूयन्ते। समासोपयोगीनि सामान्यसूत्राणि। पाणिनिना अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे सूत्रं विरचितं वर्तते प्राक्कडारात् समासः इति। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च सूत्रं षड्विधं स्मृतम् इत्यभ्युक्तोक्तरीत्या षट्प्रकारकेषु सूत्रेषु इदम्
अधिकारसूत्रमस्ति। इदमेव सूत्रं प्रधानतया समाससंज्ञां विदधाति। समाससंज्ञाविधायकं सूत्रम् अधिकारसूत्रं च भवति। समाससंज्ञां विदधाति इदं सूत्रम् उत्तरत्र अधिक्रियते च। कडारा कर्मधारये इति सूत्रपर्यन्तं समासः इति संज्ञा अधिक्रियते। प्राक्कडारात् समासः इति सूत्रस्य कडारा कर्मधारये इत्यतः प्राक् समासः इति संज्ञा प्राक् कर्तव्या इत्यर्थः। प्राक्कडारात् समासः इति सूत्रम् अत्र प्राक् पदम् आवर्तते। प्राक्कडारात् समासः इति कडारात् प्राक् पूर्वं प्राक् समासः इति संज्ञा कर्तव्या, आदौ समासः इति संज्ञा कर्तव्या इत्यस्य सूत्रस्य अर्थः आयाति। अव्ययीभावः, तत्पुरुषः, शेषो बहुव्रीः, चार्थे द्वन्द्वः इति चतुर्भिः एतैः सूत्रैः समासविशेषसंज्ञाः विधीयन्ते। अव्ययीभावः इति समासविशेषसंज्ञा, तत्पुरुषः इति समासविशेषसंज्ञा, बहुव्रीः इति समासविशेषसंज्ञा, द्वन्द्वः इति काचित् समासविशेषसंज्ञा। अत्र एतैः समासविशेषसंज्ञाभिः सह समासः इति संज्ञायाः समावेशः कर्तव्यः। समाससंज्ञया सह एतासां चतुर्णां समासविशेषसंज्ञानां समावेशः इष्टः। अतः प्राक्कडारात् समासः इत्यस्मिन् सूत्रे प्राक् पदम् आवर्तितम्। एवं च कडारात् प्राक् कडारा कर्मधारये इत्यतः प्राक् यावन्ति सूत्राणि वर्तन्ते तैः सूत्रैः तावत् सूत्रपर्यन्तं विधीयमानानां समासः इति संज्ञा प्राक् भवति इति। अर्थात् तत्तत् विशेषसंज्ञाभिः सह समाससंज्ञायाश्च अत्र समावेशो भवति। एवं च प्राक् इति पदम् आवर्त्य प्राक्कडारात् समासः इत्यस्मिन् सूत्रे समासविशेषसंज्ञाविधानात् प्राक् समासः इति संज्ञा कर्तव्या इत्युक्तम्। अन्यथा प्राक्पद आवृत्त्यभावे तत्पुरुषादिसंज्ञाभिः सह समाससंज्ञाया समावेशो न स्यात्। यतः प्रथमाध्यायस्य चतुर्थे पादे सूत्रं वर्तते आकडारादेका संज्ञा इति। कडारा कर्मधारये इति सूत्रपर्यन्तम् एकस्य एका एव संज्ञा कर्तव्या इति तस्य सूत्रस्य अर्थः। अतः एकस्य एका एव संज्ञा कर्तव्या इति तेन सूत्रेण बोधितत्वात् समाससंज्ञया सह समासविशेषसंज्ञानां तत्पुरुषादिसंज्ञानां समावेशो न स्यात्। अतः समाससंज्ञया सह समासविशेषसंज्ञानां तत्पुरुषादिसंज्ञानां समावेशार्थं प्राक्कडारात् समासः इत्यस्मिन् सूत्रे प्राक्पदम् आवर्तितम्। पाणिनीयशब्दानुशासने समासमात्रे उपयुज्यमानानि सामान्यसूत्राणि चत्वारि वर्तन्ते। तानि च समर्थः पदविधिः, सुपोधातुप्रातिपदिकयोः प्रथमानिर्दिष्टं समासोपसर्जनम्, उपसर्जनं पूर्वम् इति। एतेषां सूत्राणाम् अर्थः अत्र निरूप्यते। येषां शब्दानां परस्परं व्यपेक्षा सामर्थ्यमस्ति, अर्थात् परस्परम् अन्वयः भवति, ते शब्दाः समस्यन्ते अर्थात् एकीभवन्ति इति समर्थपदविधिः इति सूत्रस्य अर्थः। अयमर्थः समासस्य निमित्तं किम् इत्यंशस्य पाठनावसरे प्रतिपादितवान्। इतः ऊर्ध्वं सुपोधातुप्रातिपदिको इति सूत्रमधिकृत्य प्रतिपादयामि। धातुप्रातिपदिकावयवयोः सुपः लुक् स्यात् इति सुपोधातुप्रातिपदिको इति सूत्रस्य अर्थः। समासस्तावत् अलौकिकविग्रहवाक्ये एव प्रवर्तते। पूर्वमुक्तं विग्रहवाक्यं द्विविधं लौकिकम् अलौकिकं च इति। समासस्तु अथवा पञ्चवृत्तयस्तु अलौकिकविग्रहवाक्ये एव प्रवर्तते इत्युच्यते। किमर्थं तथा? यदि लौकिके एव प्रवृत्तिं स्वीकुर्मश्चेत् दोषः वर्तते। पूर्वं भूतः इत्यत्र लौकिकविग्रहवाक्ये एव समासस्य प्रवृत्तिस्वीकारे पूर्वं भूतः इत्यत्रैव प्रवृत्तिस्वीकारे अत्र समाससंज्ञायां कृतायां समासत्वात् प्रातिपदिकसंज्ञायां प्राप्तायां कृत्तद्धिसमासाश्च इति सूत्रेण ततः परं सुपोधातुप्रातिपदिको इति सूत्रेण सुपः लोपः कर्तव्यः, लुक् कर्तव्यः। तर्हि पूर्वम् इत्यत्र सुप् अम् इति, भूतः इत्यत्र विसर्गः। तर्हि उभयोः लुकि कृते पूर्वशब्दे अकारस्य श्रवणं न स्यात्। तर्हि भूतपूर्वः इत्यत्र अकारो न श्रूयेत। अतः समासस्य प्रवृत्तिः अलौकिकविग्रहवाक्ये एव वक्तव्यम्। अलौकिकविग्रहवाक्यं कथं भवति? भूतपूर्वः इत्यस्य पूर्व अम् भूत सु इत्यलौकिकं विग्रहवाक्यं। पूर्वमिदमप्युक्तं लौकिकालौकिकयोर्भेदः। लोके प्रयोक्तुम् अर्हं लौकिकं, लोके यस्य प्रयोगेन अर्थावबोधो भवति तद् लौकिकं, लौकिकं तावत् साधु भवति। लोके प्रयोक्तुम् अनर्हं यस्य कथनेन यस्य उच्चारणेन लोके अर्थावबोधो न भवति तद् अलौकिकम्, अलौकिकं तावत् असाधु। तर्हि राजन्नस्सु पुरुषसु इति गत्वा वयं लोके प्रयोगं कुर्मः तर्हि न कश्चन पुरुषः पारयति अस्य अर्थम् अवगन्तुम्। अतः एतत् तावत् लोके प्रयोक्तुम् अनर्हं वर्तते, असाधु च वर्तते। अतः पूर्व अम् भूतसु इत्यलौकिकविग्रहवाक्यावस्थायामेव समासस्य प्रवृत्तिर्भवति। समासे कृते तत ऊर्ध्वं प्रातिपदिकसंज्ञा, ततः परम् अत्र अम् सुप्रत्ययस्य च लुकि अत्र पूर्वशब्दे अकारस्य श्रवणं भवत्येव। ततः परं भूतपूर्वः इत्यत्र अकारः श्रूयते।
अतः समासस्य प्रवृत्ति अलौकिकविग्रहवाक्ये एव अङ्गीकर्तव्या। एवञ्च राजन्ङस् पुरुषसु इत्यादौ राज इत्यादावपि अलौकिकविग्रहवाक्ये षष्ठीति सूत्रेण समासे कृते समासत्वात् प्रातिपदिकसंज्ञायां सुपो धातुप्रातिपदिकसूत्रेण सुपः लुकि राजन् पुरुष इति जाते। ततः परं नकारस्य लोपे राजपुरुष इति विशिष्टस्य प्रातिपदिकसंज्ञाया सत्वात् पुनः तस्मात् सुबुत्पत्तौ राजपुरुषः इति रूपं सम्पन्नम्। अयं भवति सुपो धातुप्रातिपदिको इति सूत्रस्य अर्थः। ततः परं तृतीयं सूत्रं वर्तते प्रथमानिर्दिष्टं समास उपसर्जनम् इति। अस्य सूत्रस्य अर्थस्तु समासविधायकशास्त्रे यत् प्रथमानिर्दिष्टं तदुपसर्जनसंज्ञं स्यात् इति। यथा राजन्ङस् पुरुषसु इत्यत्र षष्ठी इति सूत्रेण समासः विधीयते। एवञ्च प्रकृते समासविधायकं शास्त्रं षष्ठी इति। तस्य सूत्रस्य अयमर्थः भवति षष्ठ्यन्तं समर्थेन सुबन्तेन सह समस्यते इति। तर्हि अत्र प्रथमानिर्दिष्टं प्रथमान्तेन उपात्तः शब्दः वर्तते षष्ठ्यन्तम् इति। एवञ्च षष्ठ्यन्तशब्दवाच्यस्य उपसर्जनसंज्ञा। तर्हि षष्ठ्यन्तं किं लक्ष्ये इति वयं पश्यामश्चेत् राजन्ङस् इति इदं पदं षष्ठ्यन्तं वर्तते, अतः तस्य उपसर्जनसंज्ञा सिद्ध्यति। तदेव कथयति एतत् समासविधायकशास्त्रे षष्ठी इत्येतत् प्रथमाविभक्तौ निर्दिष्टमस्ति, अतः षष्ठ्यन्तस्य उपसर्जनसंज्ञा सिद्ध्यति। तथा च लक्ष्ये राजन्ङस् पुरुषसु इत्यत्र राजन्ङस् इत्यस्य षष्ठ्यन्तत्वात् तस्य उपसर्जनसंज्ञा सिद्धा भवति अनेन सूत्रेण। इतः ऊर्ध्वम् उपसर्जनं पूर्वम् इति सूत्रमधिकृत्य ब्रवीमि। प्रथमानिर्दिष्टं समास उपसर्जनम् उपसर्जनं पूर्वम् अनयोः सूत्रयोः सम्बन्धः वर्तते। प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण यस्य उपसर्जनसंज्ञा विहिता तस्य पूर्वनिपातः विधीयते उपसर्जनं पूर्वमिति सूत्रेण। यस्य उपसर्जनसंज्ञा लब्धा सः समासे पूर्वत्र प्रयोक्तव्यः इति अस्य सूत्रस्य अर्थः। समस्यमाणयोः द्वयोः पदयोः कस्य पदस्य पूर्वप्रयोगः कर्तव्यः इति संशये जाते तत्र नियमकरणाय सूत्रमिदम् आरब्धं वर्तते। अन्यथा समस्यमाणयोः पदयोः पर्यायेन पूर्वप्रयोगापत्तिः। यथा राजन्ङस् पुरुषसु इत्यत्र प्रथमानिर्दिष्टं समासोपसर्जनमिति सूत्रेण राजन्ङस् इति षष्ठ्यन्तस्य उपसर्जनसंज्ञा प्राप्ता, अतः तस्य उपसर्जनं पूर्वमित्यनेन पूर्वप्रयोगः भवति। अत एव समस्तपदे राजपुरुषः इत्यत्र राजन् शब्दस्य पूर्वत्र श्रवणम्। एवं बहुव्रीहिसमासेऽपि पूर्वनिपातविधायकानि सूत्राणि वर्तन्ते। बहुव्रीहिसमासे सुभामन्त्रिते पराङ्गवत्स्वरे इत्यस्मात् सूत्रात् सुप् इति पदं सह सुपा इत्यस्मात् सूत्रात् सुपा इति पदं च अनुवर्तते। अतः तत्र सुप् इत्यस्य प्रथमानिर्दिष्टत्वात् बहुव्रीहिसमासे समस्यमाणयोः उभयोरपि पदयोः सुबन्तत्वात् उभयोरपि पर्यायेन पूर्वप्रयोगापत्या तत्र पूर्वप्रयोगनियमार्थं पाणिनिना सूत्रम् आरब्धं वर्तते सप्तमी विशेषणे बहुव्रीहौ इति। बहुव्रीहौ सप्तम्यन्तं पूर्वत्र प्रयोक्तव्यम् अथवा विशेषणवाचकं पूर्वत्र प्रयोक्तव्यम् इति तदर्थः। अतः पीतमम्बरं यस्य सः पीताम्बरः इत्यादौ अम्बरस्य विशेषणवाचकं पदं यद्वर्तते पीतमिति तस्य पूर्वप्रयोगः दृश्यते। एवं द्वन्द्वसमासे च पूर्वप्रयोगार्थं पाणिनिना सूत्राणि आरब्धानि वर्तन्ते। राजदन्तादिषु परं द्वन्द्वे घी अजाद्यदन्तम् अल्पास्तरम् इत्यादिभिः सूत्रैः अभ्यर्हितं च लघ्वक्षरं पूर्वम् इत्यादिभिः वार्तिकैश्च द्वन्द्वसमासे पूर्वनिपातः नियम्यते। इमानि सूत्राणि सर्वसमासोपयोगीनि अतिमुख्यानि सूत्राणि वर्तन्ते। यद्यपि इमानि सूत्राणि विहाय समासाय उपयुज्यमानानि अन्यानि सूत्राणि बहूनि सन्ति, कर्मधारे समासे तथा बहुव्रीहिसमासे पुंवद्भावविधायकानि सूत्राणि पुंवद्भावनिषेधकानि सूत्राणि तथा सुपोधातुप्रातिपदिकसूत्रेण विहितस्य सुब्लुकः निषेधकानि सूत्राणि एवं द्वन्द्वसमासे पूर्वनिपातविधायकानि सूत्राणि बहुव्रीहिसमासे पूर्वनिपातविधायकानि सूत्राणि समासस्य एकवद्भावविधायकानि सूत्राणि समासस्य लिङ्गविधायकानि सूत्राणि इति तथापि अत्र अतिमुख्यत्वात् एतानि सूत्राणि एव व्याख्यातानि वर्तन्ते। इतः ऊर्ध्वम् अत्र अव्ययीभावसमासम् अधिकृत्य प्रतिपादयामि। पाणिनिना 15 सूत्रैः अव्ययीभावसमासः विहितः। अव्ययीभावसमाससंज्ञाविधानाय अव्ययीभावः इति सूत्रं दृश्यते। इदं संज्ञासूत्रम् अधिकारसूत्रं च अव्ययीभावः इति इदं सूत्रम् अधिक्रियते। एवं च ततः आरभ्य तत्पुरुषः इति सूत्रात् प्राक् पर्यन्तं यैः सूत्रैः समासो विहितः तैः सूत्रैः विहितानां समासानाम् अव्ययीभावः इति संज्ञा भवति। तत्र प्राक्कडारात् समासः इति सूत्रं च अधिक्रियते। अतः अव्ययीभावसमाससंज्ञाविधानात् प्राक् समासः इति संज्ञा प्रवर्तते। एवं च समास इति संज्ञायाः अव्ययीभावः इति संज्ञायाश्च समावेशः एवं च अव्ययीभावसमासः इति व्यवहारः लब्धः एतादृशप्रयासेन। इतः ऊर्ध्वम् अव्ययीभावसमासविधायकानां सूत्राणाम् अत्र व्याख्या क्रियते।
पाणिनिना आदौ अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावाध्याया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति सूत्रेण अव्ययीभाव समासः मुख्यतः विहितः। सुभामन्त्रिते पराङ्गवत् स्वरे इत्यस्मात् सूत्रात् सुप् इति पदं सह सुपा इत्यस्मात् सूत्रात् सुपा इति पदं च अनुवर्तते। सुप् इति प्रत्ययः भवति स्वौजसमोच्छष्ठाभ्यां विस् ङेभ्यां विस् ङसिभ्यां विस् ङसोसां ञोस्सुप् इत्येतेषां प्रत्ययाणां सुप् इति संज्ञा। सप्तमी बहुवचन प्रत्ययः यः वर्तते सुप् इति पक् तदवयवः यः अन्तिमः वर्णः पकारः तेन पकारेण इत्सम्यकेन सह प्रथमैकवचन प्रत्ययः सु तयोः योजने आदिरन्तेन सहेता इति सूत्रेण प्रत्याहारे कृते सति सुप् इति प्रत्याहारः निष्पद्यते च तस्मिन् प्रत्याहारे एते 21 प्रत्ययाः अन्तर्भूताः भवन्ति। एवं च सुप् इति प्रत्ययानां संज्ञा। अतः सुप् सुपा इत्यनुवर्तनात् अत्र प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इति प्राचीनव्याकरणे स्वीकृतया परिभाषया अत्रापि सुबन्तस्य ग्रहणं भवति। एवं अन्यत्रापि सुप् सुपा इति पदम् आन्तम् अनुवर्तते अस्मिन् समासप्रकरणे। अतः सर्वत्रापि सुप् सुपा इति पदाभ्यां प्रत्ययग्रहणपरिभाषया तदन्तस्य ग्रहणमिति। अतः सुबन्तं सुबन्तेन इत्यर्थः लब्धः। सुप् इति प्रथमा विभक्त्यन्तम् अतः सुबन्तमिति, सुपा इति तृतीया विभक्त्यन्तम् अतः सुबन्तेन, एवं च सुप् सुपा इत्यस्य सुबन्तं सुबन्तेन इत्यर्थः सिद्धः। एवं च अव्ययं सुबन्तं समर्थेन सुबन्तेन सह समस्यते इत्यर्थः लब्धः। तसमर्थपदम् इति वर्तते इति कारणात् समर्थेन सुबन्तेन सहैव समासो भवति इति च अर्थः अत्र द्रष्टव्यः वर्तते। अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावाप्यया सम्प्रति शब्द प्रादुर्भाव पश्चादितानुपूर्व्य योगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति सूत्रे तत्र अव्ययम् इत्यस्य विशेषणं भवति समीप समृद्धि वृद्ध्यर्थाभावाप्यया सम्प्रति शब्द प्रादुर्भाव पश्चादितानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति। येषु अर्थेषु वर्तमानम् अव्ययं यत् सुबन्तं तद् अव्ययं सुबन्तं समर्थेन सुबन्तेन सह समस्यते इति अस्य सूत्रस्य अर्थः सम्पद्यते। अत्र सर्वेषां क्रमशः उदाहरणानि प्रदर्श्यन्ते। विभक्त्यर्थे अव्ययस्य समासे उदाहरणं हरौ इति अधिहरि। हरौ इति तत्र अधि इत्यव्ययस्य हरिशब्देन समासः। अधिसु हरिङि इत्यवस्थायाम् अत्र विभक्त्यर्थे वर्तते अधि इत्यव्ययम्। एवं च विभक्त्यर्थे वर्तमानम् अधि इत्यव्ययं समर्थेन सुबन्तेन सह समस्यते इत्युक्तत्वात् अधि सुहरिङि इति अलौकिकविग्रहवाक्ये अनेन सूत्रेण समासः। अत्र समासविधायके सूत्रे अव्ययमिति प्रथमा निर्दिष्टं, सुपा इति सुबन्तेन समर्थेन सुबन्तेन इति तृतीयान्तेन वर्तते। अतः अव्ययस्य उपसर्जनसंज्ञा तद्वाच्यस्य अव्ययसंज्ञकस्य उपसर्जनं पूर्वमित्यनेन पूर्वप्रयोगः। अतः आदौ अव्ययं विभक्ति समीप इत्यादि सूत्रेण समासो भवति। समासत्वात् सुपो धातु प्रातिपदिको सूत्रेण सुपः लुक् अधिहरि इति जाते अधि इत्यस्य उपसर्जनसंज्ञा उपसर्जनसंज्ञोत्तरम् उपसर्जनं पूर्वमित्यनेन तस्य पूर्वनिपातः अधिहरि इति जाते तस्मात् सुप्रत्ययः भवति। सुप्रत्यये कृते अव्ययीभावसमासस्य नपुंसकत्वात् अव्ययीभावश्च इति सूत्रेण अव्ययसंज्ञकत्वाच्च अव्ययीभावः इत्येकं सूत्रम् अव्ययीभावश्च इत्यपरं सूत्रम्। अव्ययीभावः इति सूत्रेण अव्ययीभावसमाससंज्ञा विशेषसंज्ञा विधीयते। अव्ययीभावश्च इति सूत्रेण अव्ययीभावस्य अव्ययमिति संज्ञा विधीयते। एवं च अव्ययीभावश्च इति सूत्रेण अव्ययसंज्ञायां विहितायाम् अधिहरि इत्यस्मात् परत्र विद्यमानस्य सुप्रत्ययस्य अव्ययादाप्सुपा इति सूत्रेण सुपः लुक् भवति। एवं च कृते सति अधिहरि इति रूपं सम्पन्नं। समीपार्थे अव्ययस्य समासे उदाहरणं कृष्णस्य समीपम् उपकृष्णम् इत्यादीनि। कृष्ण ङस् उपसु इत्यवस्थायाम् अव्ययं विभक्ति इत्यादि सूत्रेण समासे समासत्वात् प्रातिपदिकसंज्ञायां सुब्लुकि अव्ययमिति प्रथमान्तेन निर्दिष्टत्वात् तस्य उपसर्जनसंज्ञायाम् अव्ययस्य उप इत्यस्य पूर्वनिपाते उपकृष्ण इति जाते ततः सुबुत्पत्तौ उपकृष्णसु इति वर्तते। इदानीम् उपकृष्ण इत्यव्ययस्य अव्ययीभावस्य इति सूत्रेण अव्ययसंज्ञायां सत्यां तथापि अत्र सुपः अव्ययादाप्सुपै सूत्रेण सुपः लुक्न तं लुकं बाधित्वा नाव्ययीभावात् अतोऽम्पपञ्चम्या इति सूत्रेण अमादेशो भवति। अमादेशे कृते उपकृष्ण अम् इति जाते अमिपूर्वै सूत्रेण पूर्वरूपे उपकृष्णम् इति रूपम्। एवम् अन्यानि च रूपाणि ऊह्यानि। समृद्ध्यर्थे अव्ययस्य समासे उदाहरणं मध्राणां समृद्धिः सुमद्रम् इत्यादीनि। वृद्ध्यर्थे अव्ययस्य समासे उदाहरणं यवनानां वृद्धिः दुर्यवनम्। अर्थाभावे अव्ययस्य समासे उदाहरणं मक्षिकाणाम् अभावः निर्मक्षिकम् इत्यादीनि।
अत्यये अव्ययस्य समासे उदाहरणं हिमस्यात्ययः अतिहिमम् इत्यादीनि। असंप्रत्यर्थे अव्ययस्य समासे उदाहरणं निद्रा संप्रति न युज्यते इति अतिनिद्रम् इत्यादीनि। शब्दप्रादुर्भावार्थे अव्ययस्य समासे उदाहरणं हरिशब्दस्य प्रकाशः इति हरि इत्यादीनि। पश्चात् इत्यर्थे अव्ययस्य समासे उदाहरणं विष्णोः पश्चात् अणुविष्णु इत्यादीनि। यथार्थे अव्ययस्य समासे उदाहरणं अनुरूपं प्रत्यर्थम अणुज्येष्ठम सहरि इत्यादीनि। आनुपूर्व्यार्थे अव्ययस्य समासे उदाहरणम अणुज्येष्ठम इत्यादीनि। यौगपद्यार्थे अव्ययस्य समासे उदाहरणं चक्रेण युगपत् सचक्रम इत्यादीनि। सादृश्यार्थे अव्ययस्य समासे उदाहरणं हरेः सादृश्यं सहरि इत्यादीनि। संपत्त्यर्थे अव्ययस्य समासे उदाहरणं क्षत्राणां संपत् सक्षत्रम इत्यादीनि। साकल्यार्थे अव्ययस्य समासे उदाहरणं सतृणम् अत्ति इत्यादीनि। अन्तः इत्यर्थे अव्ययस्य समासे उदाहरणं साग्नि अधीते, अग्निग्रन्थपर्यन्तम् अधीते इत्यर्थः। एवं च एतेषु अर्थेषु विद्यमानस्य अव्ययस्य समर्थेन सुबन्तेन सह समासस्य उदाहरणानि दृष्टानि वर्तन्ते। इतः ऊर्ध्वं यथा सादृश्ये इति सूत्रमधिकृत्य प्रबोधयामि। एवं च अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावाप्त्यय सम्प्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इदं सूत्रमेव अव्ययीभाव समास संज्ञा विधानस्य मुख्यतमं सूत्रं भवति। अव्ययीभाव समास विधायकं सूत्रम् अति मुख्यं भवति। एवं अन्यान्यपि सूत्राणि अत्र वर्तन्ते। यथा सादृश्ये यावदवधारणे सुप्रतिना मात्रार्थे अपपरिबहिरञ्चवः पञ्चम्या अक्षशलाका संख्याः परिणा लक्षणेनाभिप्रतियाभिमुख्ये अणुर्यत् समया यस्य चायामः तिष्ठद्गुप्रभृतीनि च संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायामिति। एवं च अन्यान्यपि सूत्राणि अत्र बहूनि सन्ति अव्ययीभावसमासविधायकानि सूत्राणि। तेषां विषये विशेषतः अध्ययनं तत्तद्ग्रन्थावलोकनेन कर्तव्यम्। अथ विषयसङ्ग्रहः। अस्मिन् पाठे समासस्य परिचयः प्रदत्तः। तस्मिन् परिचये समासशब्दस्य अर्थः कः, समासस्य निमित्तं किं, समासस्य प्रभेदाः के, समासस्य लक्षणानि कानि, किं तानि समासस्य लक्षणानि युक्तानि उत न, यदि अयुक्तानि चेत् तर्हि किमर्थं प्रोक्तानि, रेखागवयन्यायवत् तानि लक्षणानि स्वीकर्तव्यानि, तेषां समासानां किं लक्षणं स्यात् इति सर्वम् उक्त्वा तत्र समासाय अपेक्षितानि मुख्यानि सूत्राणि अधिकृत्य समर्थपदविधिः सुपोधातुप्रातिपदिकयो प्रथमानिर्दिष्टं उपसर्जनं पूर्वम् इति इमानि सूत्राणि अधिकृत्य प्रोक्तं। ततः परम् अव्ययीभावसमासविधायकं सूत्रमिदस्ति अव्ययं विभक्ति समीप समृद्धि इत्यादि तत्सूत्रम् अधिकृत्य क्रमशः उदाहरणेन दृष्टं। तत्र उपकृष्णम् इत्यस्य प्रक्रिया च प्रदर्शिता वर्तते। नमो नमः।